श्री योग शांति प्रदम गणाधीश स्तोत्रम। श्री गणेशाय नमः। करदम उवाच केनोपायेन भुवस्य योग शांति प्रलभ्यते तदर्थं पूजनीयं किं तदस्तौ जनार्दन। कपिल उवाच गणेश भजनं मुख्यं शान्तिरोगप्रदं मतम् योगाकार स्वरूपं तं ब्रह्मेशं भजमानद। सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने य आदिः प्रलयान्तेस तिष्ठति शास्त्रसम्मतम्। ज्येष्ठराजं गणेशानं वेदेषु प्रवदन्ति तं गणाः समूहरूपाश्च तेषां स्वामी प्रकथ्यते। नाना जगत्स्वरूपं वेदेह रूपं कृतं मुने नाना ब्रह्ममयं तेन शिरः कृतं महात्मना। यस्माज्जातमिदं यत्र हान्ते गच्छति महामते तद्देते गजशब्दाख्यं शिरस्तेन गजाननः। त्रिविधं भेदयुक्तं यत् खण्डं वैतुरीयकं तयोर्योगे गणेशोऽयं देहमस्तकयोर्गतः। चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा। मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका। तयो स्वामी गणाधीश सृष्टिते नित्यं प्रतिष्ठतः। चिन्तामणिर्महाभागो लभ्यते योगसेवया। पञ्चधा चित्तमुत्सर्ज्य तदश्चर्यं तथैव च योगः शान्तिमयः सद्यः प्राप्तये ब्रह्मणस्पतिः। तस्मात् तं भज मन्त्रेण काक्षरेण महामुने तेन तुष्टो गणेशानो योगं दास्यति शान्तिदं। केनोपायेन भुवस्य योग शान्तिः प्रलभ्यते तदर्थं पूजनीयं किं तदस्तौ जनार्दन। कपिल उवाच गणेश भजनं मुख्यं शान्तिरोगप्रदं मतं योगाकार स्वरूपं तं ब्रह्मेशं भजमानद। सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने य आदिः प्रलयान्तेस तिष्ठति शास्त्रसम्मतम्। ज्येष्ठराजं गणेशानं वेदेषु प्रवदन्ति तं गणाः समूहरूपाश्च तेषां स्वामी प्रकथ्यते। नाना जगत्स्वरूपं वेदेह रूपं कृतं मुने नाना ब्रह्ममयं तेन शिरः कृतं महात्मना। यस्माज्जातमिदं यत्र हान्ते गच्छति महामते तद्देते गजशब्दाख्यं शिरस्तेन गजाननः। त्रिविधं भेदयुक्तं यत् खण्डं वैतुरीयकं तयोर्योगे गणेशोऽयं देहमस्तकयोर्गतः। चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा। मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका। तयो स्वामी गणाधीश सृष्टिते नित्यं प्रतिष्ठतः। चिन्तामणिर्महाभागो लभ्यते योगसेवया। पञ्चधा चित्तमुत्सर्ज्य तदश्चर्यं तथैव च योगः शान्तिमयः सद्यः प्राप्तये ब्रह्मणस्पतिः। तस्मात् तं भज मन्त्रेण काक्षरेण महामुने तेन तुष्टो गणेशानो योगं दास्यति शान्तिदं। केनोपायेन भुवस्य योग शान्तिः प्रलभ्यते तदर्थं पूजनीयं किं तदस्तौ जनार्दन। कपिल उवाच गणेश भजनं मुख्यं शान्तिरोगप्रदं मतं योगाकार स्वरूपं तं ब्रह्मेशं भजमानद। सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने य आदिः प्रलयान्तेस तिष्ठति शास्त्रसम्मतम्। ज्येष्ठराजं गणेशानं वेदेषु प्रवदन्ति तं
गणः समूहरूपाश्च तेषां स्वामी प्रकथ्यते नानाजगत्स्वरूपं वेदेहरूपं कृतं मुने नानाब्रह्ममयं तेन शिरः कृतं महात्मना यस्माज्जातमिदं यत्र हान्ते गच्छति महामते तद्देते गजशब्दाख्यं शिरस्तेन गजाननः त्रिविधं भेदयुक्तं यत् खण्डं वैतुरीयकं तयोर्योगे गणेशोऽयं देहमस्तकयोर्गतः चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका तयो स्वामी गणाधीश सृष्टिते नित्यं प्रतिष्ठतः चिन्तामणिर्महाभागो लभ्यते योगसेवया पञ्चधा चित्तमुत्सर्ज्य तदश्चर्यं तथैव च योगः शान्तिमयः सद्यः प्राप्तये ब्रह्मण्यस्पतिः तस्मात् तं भज मन्त्रेण काक्षरेण महामुने तेन तुष्टो गणेशानो योगं दास्यति शान्तिदं केनोपायेन भुवस् योगशान्तिः प्रलभ्यते तदर्थं पूजनीयं किं तदस्तौ जनार्दन कपिल उवाच गणेश भजनं मुख्यं शान्तिरोगप्रदं मतं योगाकारस्वरूपं तं ब्रह्मेशं भजमानद सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने य आदिः प्रलयान्तेस तिष्ठति शास्त्रसम्मतं ज्येष्ठराजं गणेशानं वेदेषु प्रवदन्ति तं गणः समूहरूपाश्च तेषां स्वामी प्रकथ्यते नानाजगत्स्वरूपं वेदेहरूपं कृतं मुने नानाब्रह्ममयं तेन शिरः कृतं महात्मना यस्माज्जातमिदं यत्र हान्ते गच्छति महामते तद्देते गजशब्दाख्यं शिरस्तेन गजाननः त्रिविधं भेदयुक्तं यत् खण्डं वैतुरीयकं तयोर्योगे गणेशोऽयं देहमस्तकयोर्गतः चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका तयो स्वामी गणाधीश सृष्टिते नित्यं प्रतिष्ठतः चिन्तामणिर्महाभागो लभ्यते योगसेवया पञ्चधा चित्तमुत्सर्ज्य तदश्चर्यं तथैव च योगः शान्तिमयः सद्यः प्राप्तये ब्रह्मण्यस्पतिः तस्मात् तं भज मन्त्रेण काक्षरेण महामुने तेन तुष्टो गणेशानो योगं दास्यति शान्तिदं केनोपायेन भुवस् योगशान्तिः प्रलभ्यते तदर्थं पूजनीयं किं तदस्तौ जनार्दन कपिल उवाच गणेश भजनं मुख्यं शान्तिरोगप्रदं मतं योगाकारस्वरूपं तं ब्रह्मेशं भजमानद सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने य आदिः प्रलयान्तेस तिष्ठति शास्त्रसम्मतं ज्येष्ठराजं गणेशानं वेदेषु प्रवदन्ति तं गणः समूहरूपाश्च तेषां स्वामी प्रकथ्यते नानाजगत्स्वरूपं वेदेहरूपं कृतं मुने नानाब्रह्ममयं तेन शिरः कृतं महात्मना यस्माज्जातमिदं यत्र हान्ते गच्छति महामते तद्देते गजशब्दाख्यं शिरस्तेन गजाननः त्रिविधं भेदयुक्तं यत् खण्डं वैतुरीयकं तयोर्योगे गणेशोऽयं देहमस्तकयोर्गतः चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका तयो स्वामी गणाधीश
सृष्टिते नित्यं प्रतिष्ठतः चिन्तामणिर्महाभागो लभ्यते योगसेवया पञ्चधा चित्तमुत्सर्ज्य तदश्चर्यं तथैव च योगः शान्तिमयः सद्यः प्राप्तये ब्रह्मण्यस्पतिः तस्मात् तं भज मन्त्रेण काक्षरेण महामुने तेन तुष्टो गणेशानो योगं दास्यति शान्तिदं केनोपायेन भुवस्य योगशान्तिः प्रलभ्यते तदर्थं पूजनीयं किं तदस्तौ जनार्दन। कपिल उवाच गणेश भजनं मुख्यं शान्तिरोगप्रदं मतं योगाकारस्वरूपं तं ब्रह्मेशं भजमानद सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने य आदिः प्रलयान्तेस तिष्ठति शास्त्रसम्मतं ज्येष्ठराजं गणेशानं वेदेषु प्रवदन्ति तं गणाः समूहरूपाश्च तेषां स्वामी प्रकथ्यते नानाजगत्स्वरूपं वेदेहरूपं कृतं मुने नानाब्रह्ममयं तेन शिरः कृतं महात्मना यस्माज्जातमिदं यत्र हान्ते गच्छति महामते तद्देते गजशब्दाख्यं शिरस्तेन गजाननः त्रिविधं भेदयुक्तं यत् खण्डं वैतुरीयकं तयोर्योगे गणेशोऽयं देहमस्तकयोर्गतः चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका तयो स्वामी गणाधीश सृष्टिते नित्यं प्रतिष्ठतः चिन्तामणिर्महाभागो लभ्यते योगसेवया पञ्चधा चित्तमुत्सर्ज्य तदश्चर्यं तथैव च योगः शान्तिमयः सद्यः प्राप्तये ब्रह्मण्यस्पतिः तस्मात् तं भज मन्त्रेण काक्षरेण महामुने तेन तुष्टो गणेशानो योगं दास्यति शान्तिदं केनोपायेन भुवस्य योगशान्तिः प्रलभ्यते तदर्थं पूजनीयं किं तदस्तौ जनार्दन। कपिल उवाच गणेश भजनं मुख्यं शान्तिरोगप्रदं मतं योगाकारस्वरूपं तं ब्रह्मेशं भजमानद सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने य आदिः प्रलयान्तेस तिष्ठति शास्त्रसम्मतं ज्येष्ठराजं गणेशानं वेदेषु प्रवदन्ति तं गणाः समूहरूपाश्च तेषां स्वामी प्रकथ्यते नानाजगत्स्वरूपं वेदेहरूपं कृतं मुने नानाब्रह्ममयं तेन शिरः कृतं महात्मना यस्माज्जातमिदं यत्र हान्ते गच्छति महामते तद्देते गजशब्दाख्यं शिरस्तेन गजाननः त्रिविधं भेदयुक्तं यत् खण्डं वैतुरीयकं तयोर्योगे गणेशोऽयं देहमस्तकयोर्गतः चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका तयो स्वामी गणाधीश सृष्टिते नित्यं प्रतिष्ठतः चिन्तामणिर्महाभागो लभ्यते योगसेवया पञ्चधा चित्तमुत्सर्ज्य तदश्चर्यं तथैव च योगः शान्तिमयः सद्यः प्राप्तये ब्रह्मण्यस्पतिः तस्मात् तं भज मन्त्रेण काक्षरेण महामुने तेन तुष्टो गणेशानो योगं दास्यति शान्तिदं केनोपायेन भुवस्य योगशान्तिः प्रलभ्यते तदर्थं पूजनीयं किं तदस्तौ जनार्दन। कपिल उवाच गणेश भजनं मुख्यं शान्तिरोगप्रदं मतं योगाकारस्वरूपं तं
ब्रह्मेशं भजमानद। सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने। य आदिः प्रलयान्तेस तिष्ठति शास्त्रसम्मतं। ज्येष्ठराजं गणेशानं वेदेषु प्रवदन्ति तं। गणाः समूहरूपाश्च तेषां स्वामी प्रकथ्यते। नानाजगत्स्वरूपं वेदेहरूपं कृतं मुने। नानाब्रह्ममयं तेन शिरः कृतं महात्मना। यस्माज्जातमिदं यत्र हान्ते गच्छति महामते। तद्देते गजशब्दाख्यं शिरस्तेन गजाननः। त्रिविधं भेदयुक्तं यत् खण्डं वैतुरीयकं। तयोर्योगे गणेशोऽयं देहमस्तकयोर्गतः। चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा। मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका। तयो स्वामी गणाधीश सृष्टिते नित्यं प्रतिष्ठतः। चिन्तामणिर्महाभागो लभ्यते योगसेवया। पञ्चधा चित्तमुत्सर्ज्य तदश्चर्यं तथैव च। योगः शान्तिमयः सद्यः प्राप्तये ब्रह्मण्यस्पतिः। तस्मात् तं भज मन्त्रेण काक्षरेण महामुने। तेन तुष्टो गणेशानो योगं दास्यति शान्तिदम्। केनोपायेन भुवस् योगशान्तिः प्रलभ्यते। तदर्थं पूजनीयं किं तदस्तौ जनार्दन। कपिल उवाच गणेश भजनं मुख्यं शान्तिरोगप्रदं मतं। योगाकारस्वरूपं तं ब्रह्मेशं भजमानद। सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने। य आदिः प्रलयान्तेस तिष्ठति शास्त्रसम्मतं। ज्येष्ठराजं गणेशानं वेदेषु प्रवदन्ति तं। गणाः समूहरूपाश्च तेषां स्वामी प्रकथ्यते। नानाजगत्स्वरूपं वेदेहरूपं कृतं मुने। नानाब्रह्ममयं तेन शिरः कृतं महात्मना। यस्माज्जातमिदं यत्र हान्ते गच्छति महामते। तद्देते गजशब्दाख्यं शिरस्तेन गजाननः। त्रिविधं भेदयुक्तं यत् खण्डं वैतुरीयकं। तयोर्योगे गणेशोऽयं देहमस्तकयोर्गतः। चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा। मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका। तयो स्वामी गणाधीश सृष्टिते नित्यं प्रतिष्ठतः। चिन्तामणिर्महाभागो लभ्यते योगसेवया। पञ्चधा चित्तमुत्सर्ज्य तदश्चर्यं तथैव च। योगः शान्तिमयः सद्यः प्राप्तये ब्रह्मण्यस्पतिः। तस्मात् तं भज मन्त्रेण काक्षरेण महामुने। तेन तुष्टो गणेशानो योगं दास्यति शान्तिदम्। केनोपायेन भुवस् योगशान्तिः प्रलभ्यते। तदर्थं पूजनीयं किं तदस्तौ जनार्दन। कपिल उवाच गणेश भजनं मुख्यं शान्तिरोगप्रदं मतं। योगाकारस्वरूपं तं ब्रह्मेशं भजमानद। सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने। य आदिः प्रलयान्तेस तिष्ठति शास्त्रसम्मतं। ज्येष्ठराजं गणेशानं वेदेषु प्रवदन्ति तं। गणाः समूहरूपाश्च तेषां स्वामी प्रकथ्यते। नानाजगत्स्वरूपं वेदेहरूपं कृतं मुने। नानाब्रह्ममयं तेन शिरः कृतं महात्मना। यस्माज्जातमिदं यत्र हान्ते गच्छति महामते। तद्देते गजशब्दाख्यं शिरस्तेन गजाननः। त्रिविधं भेदयुक्तं यत् खण्डं वैतुरीयकं।
तयोर्योगे गणेशोऽयं देहमस्तकयोर्गतः चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका तयो स्वामी गणाधीश सृष्टिते नित्यं प्रतिष्ठतः चिन्तामणिर्महाभागो लभ्यते योगसेवया पञ्चधा चित्तमुत्सर्ज्य तदश्चर्यं तथैव च योगः शान्तिमयः सद्यः प्राप्तये ब्रह्मण्यस्पतिः तस्मात् तं भज मन्त्रेण काक्षरेण महामुने तेन तुष्टो गणेशानो योगं दास्यति शान्तिदं केनोपायेन भुवस्य योगशान्तिः प्रलभ्यते तदर्थं पूजनीयं किं तदस्तौ जनार्दन कपिल उवाच गणेश भजनं मुख्यं शान्तिरोगप्रदं मतं योगाकारस्वरूपं तं ब्रह्मेशं भजमानद सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने य आदिः प्रलयान्तेस तिष्ठति शास्त्रसम्मतं ज्येष्ठराजं गणेशानं वेदेषु प्रवदन्ति तं गणाः समूहरूपाश्च तेषां स्वामी प्रकथ्यते नानाजगत्स्वरूपं वेदेहरूपं कृतं मुने नानाब्रह्ममयं तेन शिरः कृतं महात्मना यस्माज्जातमिदं यत्र हान्ते गच्छति महामते तद्देते गजशब्दाख्यं शिरस्तेन गजाननः त्रिविधं भेदयुक्तं यत् खण्डं वैतुरीयकं तयोर्योगे गणेशोऽयं देहमस्तकयोर्गतः चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका तयो स्वामी गणाधीश सृष्टिते नित्यं प्रतिष्ठतः चिन्तामणिर्महाभागो लभ्यते योगसेवया पञ्चधा चित्तमुत्सर्ज्य तदश्चर्यं तथैव च योगः शान्तिमयः सद्यः प्राप्तये ब्रह्मण्यस्पतिः तस्मात् तं भज मन्त्रेण काक्षरेण महामुने तेन तुष्टो गणेशानो योगं दास्यति शान्तिदम् इति श्री मुद्गलपुराणान्तर्गतं श्रीगणाधीशस्तोत्रं सम्पूर्णम्।